జన్మ నక్షత్రాలలో తొమ్మిదో నక్షత్రమైన ఆశ్లేష నక్షత్రంలో పుట్టిన వారి కోసం ఈ మంత్రం సర్పమూలాయ చ ఆశ్లేషాయే తన్నో ఆశ్లేష ప్రచోదయాత్ సర్పమూలాయ విద్మహే आश्लेषाय च धीमहि तन्नो आश्रयशः प्रचोदयात् सर्पमूलाय विद्महे आश्लेषाय च धीमहि तन्नो आश्लेषः प्रचोदयात् सर्पमूलाय विद्महे आश्लेषाय च धीमहि तन्नो आश्रयशः प्रचोदयात् सर्पमूलाय विद्महे आश्लेषाय च धीमहि तन्नो आश्रेषः प्रचोदयात् सर्पमूलाय विद्महे आश्लेषाय च धीमहि तन्नो आश्लेषः प्रचोदयात् सर्पमूलाय विद्महे आश्लेषाय च धीमहि तन्नो आश्रयेषः प्रचोदयात् सर्पमूलाय विद्महे आश्लेषाय च धीमहि तन्नो आश्रयशः प्रचोदयात् सर्पमूलाय विद्महे आश्लेषाय च धीमहि तन्नो आश्लेषः प्रचोदयात्